त्रितलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैबिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभै तव पूजां करिष्यामि एकबिल्वं शिवार्पणं महादानं। तिलपर्वत तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे वृतं स्थित्वा निराहारो महेश्वरा नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणं रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटकानि च एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रञ्च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणं सालग्रामेषु विप्राणाम् तटाकं दशकूपयो यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणं दन्तिकोटिसहस्रेषु अश्वमेधशतकृतौ च कोटिकन्यामृहादानं एकबिल्वं शिवार्पणं बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकवृतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तथा अनेकजन्मपापानि एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पटे शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्